सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। मदनमोहनमालवीयः विश्वविद्यालयस्य संस्थापनाय कृतनिश्चयः आसीत्। तदर्थं धनसङ्ग्रहाय सर्वत्र परिभ्रमति स्म सः। अथ एकदा कोलकत्तापत्तने कस्यचित् श्रेष्ठिनः गृहं प्राप्तवान् सः। गृहाङ्गणे श्रेष्ठिबालः अग्निपेटिकया सह क्रीडन् आसीत्। बालेन काचित् अग्निशलाका प्रज्वालिता। आकस्मिकतया तत्र आगतः श्रेष्ठी बालस्य मुखे चपेटिकां दत्त्वा बालं भर्त्सितवान्। कथम् अग्निशलाकां विना कारणं व्यर्थीकृता त्वया इति। एतद् दृष्टवान् मालवीयवर्यः अयोग्यस्थाने आगतः अहम्, एषः तु महाकृपणः इति भाति। शलाकामात्राय बालं ताडयितुम् उद्यतात् एतस्मात् दानस्य प्राप्त्याशा व्यर्था एव इति विचिन्त्य ततः निवर्तनाय उद्यतः। तावता सः श्रेष्ठी तम् अपश्यत्। श्रीमन्, आगच्छतु आर्य, अङ्गणम् आगत्य किमर्थं प्रतिगम्येत? आगमनस्य किं विशेषप्रयोजनम् इति अपृच्छत् सः। मदनमोहनवर्यः गृहं प्रविश्य विश्वविद्यालयसंस्थापनानिर्णयं श्रावयित्वा तदर्थं धनसङ्ग्रहणाय आगतः अहम् इति सङ्कोचेन अवदत्। अहो, एतत् अत्युत्तमं कार्यं, मम अल्पं दानं स्वीकरोतु भवान् इति वदन् सः श्रेष्ठी मालवीयवर्यस्य हस्ते 50,000 धनं संस्थापितवान्। विना परीक्षणं कल्पनातीतं दानं कृतवतः श्रेष्ठिनः दानवीरतां दृष्ट्वा मालवीयवर्यः आश्चर्येण स्तब्धः। स्वस्य भावनां गोपयितुम् अशक्तः सः अवदत्, अग्निशलाकामात्रस्य अपव्ययाय पुत्रस्य ताडयिता भवान् ईदृशं विपुलं द्रव्यं दद्यात् इति मया न ऊहितम् आसीत्। तदा श्रेष्ठी अवदत्, योग्यस्थाने महतः धनस्य विनियोगः अवश्यमेव करणीयः। तदेव कृतं मया, किन्तु अनुचिते स्थाने रूप्यकमात्रम् अपि न व्ययितव्यम्। तदर्थं पुत्रः मया भर्त्सितः।